ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तस्त्रीलिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्य अस्माकं क्रमे तत्र प्रथमः पाठः गतपाठः प्रवृत्तः। अस्मिन् प्रथमे पाठे तत्र वयम् आदौ तावत् हकारान्तस्त्रीलिङ्गशब्दानां विषये पठनम् आरब्धवन्तः। तत्र उपानः इति शब्दस्य रूपाणि दृष्टानि। उपानत उपानद उपानहौ उपानहः इत्यादीनि रूपाणि साधितानि। तत्र नहोधः इति एकं सूत्रं पठितं। नः हस्य धः स्यात् झलिपदान्ते च इति अर्थः दृष्टः इति। तत्र अयम् एकः शब्दः तत्र व्याख्यातः। ततश्च उष्णिः इति अपरः शब्दः, तस्यापि रूपाणि दृष्टानि। तत्र उत्पूर्वात् ष्णिः धातोः नाम ष्णिः प्रीतौ इत्यस्मात् धातोः ऋत्युक्तदृगि इत्यादि सूत्रे क्विन् निपात्यते। निपातनादेव दलोपषत्वे नाम दलोपस्य दकारस्य लोपः षत्वञ्च तत्र उच्यते। ततः क्विन्नन्तत्वात् कुत्वेन हस्य घः भवति, जस्तु चर्त्वञ्च भवति, उष्णिक् उष्णिग् इति रूपद्वयं तत्र सिद्धं भवति। ततः उष्णिहौ उष्णिः उष्णिग्भ्याम् उष्णिक्षु इत्यादीनि अन्यानि अपि रूपाणि तत्र अस्माभिः साधितानि। ततश्च हकारान्ताः शब्दाः एवं रीत्या पठिताः। तदनन्तरं वकारान्तेषु शब्देषु दिव् इति शब्दमादाय अस्माभिः तत्र रूपाणि दृष्टानि। द्यौः दिवौ दिवः, द्युभ्यां द्युषु इत्यादीनि रूपाणि दिवशब्दस्यापि साधितानि। ततः तत्र रेफान्ताः शब्दाः पठितुम् आरब्धाः। तत्र गिर् इति शब्दः आदौ पठितः। गृनिगरणे इत्यस्मात् क्विप् प्रत्यये सति ऋतैर्धातोः इत्यादिभिः सूत्रैः तत्र गिर् इति शब्दः साधितः। तस्य गीः गिरौ गिरः, गिरं गिरौ गिरः इत्यादीनि रूपाणि अपि अस्माभिः साधितानि। एतावान् विशेषः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे प्रकरणस्यास्य नाम हलन्तस्त्रीलिङ्गप्रकरणस्य प्रथमः पाठः प्रवृत्तः। अधुना तावत् तत्र हलन्तस्त्रीलिङ्गप्रकरणस्यास्य अस्माकं क्रमे द्वितीयः पाठः तत्र भवति आरब्धः। अस्मिन् द्वितीये पाठे रेफान्तेषु एव शब्देषु अस्माभिः अग्रिमः शब्दः तत्र पठनीयः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं पठिताः। अथ रेफान्ताः निरूप्यन्ते। तत्र गृनिगरणे क्विप् ऋत इद्धातोः इति इत्त्वं रपरत्वं गिरशब्दात् सुबुत्पत्तिः सोर्लोपः रोर्वधायाः इति दीर्घः रेफस्य विसर्ग इति भावः भ्यामादौ तु हलि रवोः इति दीर्घः गीर्भ्याम् इत्यादि गीर्षु इत्येवं तत्र इमाः पङ्क्तयः स्पृष्टाः। अधुना इतः अग्रे व्याख्यापि द्रष्टव्या वर्तते। मूले अपि एवं पूः इति यदुक्तं तद्विषये अपि पठनीयम् अस्ति। तर्हि तत्र कथयति व्याख्याता गीर्वदित्यर्थः नाम पूः पुरौ पुरः इत्यादीनि रूपाणि अपि तत्र गीः इति शब्दवदेव सिद्ध्यन्ति इति भावः
सम्यक्। आं तर्हि कथयति नाम पुर् इत्यस्य शब्दस्य सिद्धिं कथयन्नस्ति व्याख्याता। कथयति पृ पालनपूर्णयोः नाम पृ इति धातुः वर्तते, तस्मात् क्विब् भवति उदोष्ठ्यपूर्वस्य इत्यनेन उत्वं भवति, रपरत्वञ्च। सम्यक्। उर् इति भवति नाम ऋवर्णस्य स्थाने उदादेशः स च रपरः सन् प्रवर्तते उरन् रपरः इत्यनेन, अतः उत्वं भवति। रपरत्वं नाम उर् इति आदेशः आहत्य भवति प उर् पुर् इति जायते। कथयति पुरशब्दात् सोर्लोपः नाम क्विवन्तत्वात् प्रातिपदिकसंज्ञा भवति, अतः प्रातिपदिकमस्य सिद्धं भवति। कथयति पुरशब्दात् सोर्लोपः पुर् इत्येव अवशिष्यते। अग्रे कथयति रोरुपधाया नाम सूत्रैकदेशं केवलं कथयति रो इति दीर्घः, अर्थात् रोरुपधाया दीर्घ इकः इत्यनेन सूत्रेण तत्र दीर्घो भवति। अग्रे कथयति रेफस्य विसर्गः इति भावः नाम रेफस्य स्थाने विसर्गो भवति। सम्यक्। तर्हि कथं रूपाणि? तदेव पूः पुरौ पुरः एवं रीत्या सम्बोधने हे पूः हे पुरौ हे पुरः। ततः द्वितीयायां पुरं पुरौ पुरः, तृतीया गिरा तत्र गिर् शब्दवदेव रूपाणि खलु, अतः पुरा पूर्भ्यां पूर्भिः। चतुर्थ्यां पुरे पूर्भ्यां पूर्भ्यः, पञ्चम्यां पुरः पूर्भ्यां पूर्भ्यः, षष्ठ्यां पुरः पुरोः पुरां, सप्तम्यां पुरिपुरोः पूर्षु। एवं रीत्या रूपाणि इमानि तत्र ज्ञेयानि। सम्यक्। ततः अग्रे कथ्यते नाम अग्रे चतुरशब्दः इदानीं पठ्यते अस्माभिः। तत्र हलन्तपुल्लिङ्गप्रकरणे अपि चतुरशब्दः पठितः, स्त्रीलिङ्गे अपि तस्य रूपाणि भवन्ति, तद्विषये अधुना पठ्यते। नपुंसकलिङ्गे अपि रूपाणि भवन्ति, तानि च नपुंसकलिङ्गप्रकरणे अग्रे पठिष्यन्ते। आम्। कथयति व्याख्याता मूलं प्रति इङ्गितं करोति चतुरश्चतस्रादेश इति मूले उक्तं खलु चतुरश्चतस्रादेशः। कथयति जश्चसोः स्त्रीलिङ्गस्य चतुरशब्दस्य त्रिचतुरोः स्त्रियां तिसृचतुसृ इत्यनेन इति भावः। इदं च सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते, अतः एतेन सूत्रेण तत्र त्रिशब्दमादाय पठितमासीत्, परन्तु चतुर्शब्दस्य सन्दर्भः अधुना उपस्थितः इति कृत्वा चतुर्शब्दविषयकम् उदाहरणम् अधुना अत्र प्रदीयमानं वर्तते अथवा अस्माभिः पठ्यमानं वर्तते। सम्यक्। आम्। तर्हि जषसोः स्त्रीलिङ्गस्य चतुर्शब्दस्य त्रिचतुरोः स्त्रियाम् इत्यनेन इति भावः। आम्। एतेन चतुर्शब्दस्य स्थाने चतस्र इति आदेशः। कथयति चतस्र इति मूले चतस्रः इति प्रथमान्तं रूपं प्रदत्तं खलु, नित्यबहुवचनान्तमिदम् इति कृत्वा बहुवचने एव अत्र रूपाणि भवन्ति। सम्यक्। कथयति परत्वात् चतुरनुडुः रामदात्तः इति आमं बाधित्वा चतस्रभावे यण् इति नाम चतुरनुडुः रामदात्तः इत्यनेन सूत्रेण अत्र आं प्राप्तः, परन्तु सः आं तु अत्र न भवति, तस्य बाधं नाम तं चतुरनुडुः रामदात्तम् इत्यनेन विधीयमानम् आमं प्रबाध्य प्रकृते चतस्र इति आदेशः एव भवति इति भावः। आम्। एवं खलु, यतोहि परत्वम् अस्य वर्तते, अतः अष्टाध्याय्यम्। अग्रे कथयति चतुस्रभावे कृते आं तु न नाम चतुस्रभावं कुर्मः आदौ केन त्रिचतुरोः स्त्रियां तिसृचतस्र, तदनन्तरं तस्य स्थाने आम् इति आदेशं कुर्मः इति चेत् तथा न भवति। कुतः? विप्रतिषेधे यद्बाधितं तद्बाधितमेव नाम तुल्यबलविरोधे सति यस्य बाधः जातः तस्य बाधः भवत्येव, सः पुनः न प्रवर्तते।
इति न्यायात् इति स्थानिवत्सूत्रे भाष्ये स्पष्टं। नाम स्थानिवदादेशो न द्विधौ इति सूत्रे भाष्ये अयं विषयः स्पष्टतया उक्तः वर्तते इति भावः। सम्यक्। ततः अग्रे तर्हि प्रथमा बहुवचने चतस्रः इति रूपं मूले प्रदत्तं वर्तते। द्वितीया बहुवचने चतस्रः यणं भवति तावदेव। तृतीयायां चतस्रभिः, चतुर्थ्यां चतस्रभ्यः, पञ्चम्यां चतस्रभ्यः, षष्ठ्यां रूपं प्रदत्तं वर्तते चतस्ॄणां। यतोहि तत्र यः विशेषः पठितः तं विशेषं स्मारयति, कथयति। न तिसृ चतसृ इति दीर्घनिषेधः इति रेफान्तः। इति रेफान्तः तु पश्चात्, परन्तु प्रकृते दीर्घः प्राप्तः भवति केन? नुट् भवति खलु। नुटि सति नामी इत्यनेन दीर्घः स्यात्। दीर्घः यदि स्यात् तर्हि मातॄणां पितॄणाम् इति वद चतसॄणाम् इति रूपं स्यात्। परन्तु न तिसृ चतसृ इति तिसृशब्दनिरूपणवेलायां तत्र पुल्लिङ्गे अस्माभिः पठितमेव वर्तते, अजन्तस्त्रीलिङ्गे अपि पठितं वर्तते। अधुना तावत् हलन्तपुल्लिङ्गप्रकरणे अपि तत्र चतुर्शब्दविषये अपि सः नियमः स्मर्तव्यः। यतोहि चतुर्शब्दविषये अपि सः निषेधः उच्यते, न तिसृ चतसृणाम् इति कृत्वा। एवं खलु। क्षन्तव्यः, न तिसृ चतसृ इति, न तिसृ चतसृणाम् इति नास्ति सूत्रं, न तिसृ चतसृ इति दीर्घनिषेधः। व्याख्याता कथयति इति रेफान्ताः, नाम रेफान्ताः शब्दाः सम्पन्नाः भवन्ति। मूले अपि उक्तम् इति रेफान्ताः इति। सम्यक्। इदानीं हयवरट् नाम रट् रेफान्तः पठितः। इदानीं साक्षात् अग्रे हयवरट् लण् ञमगणनं मकारः अत्र स्वीकृतः वर्तते। तत्र कथयति व्याख्याता, अथ मकारान्ताः निरूप्यन्ते, नाम मकारान्ताः सन्ति ये शब्दाः तेषां निरूपणम् अधुना क्रियते इति भावः। तत्र उच्यते किम इति मूले, नाम किं शब्दः अत्र नाम मकारान्तत्वेन स्वीकृतः वर्तते। सर्वनामशब्दः च सः भवति, तस्य स्त्रीलिङ्गे रूपाणि अस्माभिः साधनीयानि वर्तन्ते। कथयति किमः कादेशे टाप्। व्याख्याता कथयति किं शब्दात् स्त्रीलिङ्गात् विभक्तौ, नाम स्त्रीलिङ्गवाचकात् किं शब्दात् विभक्तौ, नाम विभक्तिपरतः, नाम सुप्रत्यये परतः, अथवा या कापि विभक्तिः भवतु नाम तस्यां विभक्तौ परतः किमः कः इति प्रकृतेः कादेशे कृते खलु। किमः कः इति सूत्रं पूर्वं पठितं, तेन क इति आदेशः भवति। कथयति अदन्तत्वात् टाप् इत्यर्थः। अदन्तत्वं भवति, अतः टाप् प्रत्ययः भवति। क आ का सुप्रत्ययः, तस्य हल्ङ्यादिना लोपः भवति इति भावः। एवं खलु। मूले उक्तं खलु किमः कादेशे टाप् काके काः सर्वावत् इति। अर्थात् सर्वा इति शब्दः आकारान्तः स्त्रीलिङ्गे यथा साधितः तद्वदेव रूपाणि अत्र भवन्ति इति भावः। कथयति सर्वा शब्दवदित्यर्थः। कथयति सर्वनाम्नो वृत्तिमात्रे पुंवदभावः इति न शब्दस्वरूपस्य गौणतया कदापि सर्वनामत्वाभावात् इति भावः। एतं पश्चात् वदिष्यामि। आदौ तत्र रूपाणि एकवारं वदामः। तर्हि का कौ क्षन्तव्यः, का के काः, कां के काः, कया काभ्यां काभिः, चतुर्थ्यां कस्यै काभ्यां काभ्यः, पञ्चम्यां कस्याः काभ्यां काभ्यः, तृतीया बहुवचने काभिः, षष्ठ्यां कस्याः कयोः कासां, सप्तम्यां कस्यां कयोः कासु इति सर्वाशब्दस्य यथा रूपाणि साधितानि तद्वदेव प्रकृतेपि रूपाणि साधनीयानि। सम्यक्। इदानीं दीक्षितमहोदयेन मूले सर्वावत् इति उदाहृतं खलु।
तत्र सर्वावतिति कथम् उक्तं? वृत्तिः अस्ति, तद्धितवृत्तिः अस्ति, वतिप्रत्ययः तद्धितेषु पठ्यते। अतः सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इति एकं वार्तिकम् अग्रे पठिष्यते। तेन प्रकृते सर्वा इत्यस्य पुंवद्भावः भवेत्। सर्ववत् नाम पुंवद्भावत्वेन टापः निवृत्तिः स्यात्। अतः दीक्षितेन मूले सर्वावत् इति न वक्तव्यं, सर्ववत् इति वक्तव्यम्। एवं खलु? परन्तु अत्र उच्यते तथा न। तदेव अत्र प्रतिपाद्यमानम् अस्ति। नाम रूपसाधुत्वं कथं तत् प्रतिपाद्यमानम् अस्ति। कथयति व्याख्याता कथयति यद्यपि मूले अयं शब्दः, मूले अयं विचारः नास्ति, तथापि अत्र उच्यमानं वर्तते। कथयति सर्वनाम्नः वृत्तिमात्रे पुंवद्भावः इति न भवति इति वार्तिकम् अग्रे पठिष्यते अस्माभिः विस्तरेण। कथयति शब्दस्वरूपपरस्य गौणतया, नाम शब्दस्वरूपं यद् भवति तस्य गौणत्वेन कथयति कदापि सर्वनामत्वाभावादिति भावः, नाम तस्य सर्वनामत्वस्य अभावः एव भवति। सर्वनामत्वाभावात् नाम शब्दस्वरूपस्य सर्वनामत्वं, नाम शब्दस्वरूपस्य गौणतया तस्य सर्वनामत्वं न भवति। नाम प्रकृते नाम शब्दस्य स्वरूपं गृहीत्वा तस्य निर्देशः कृतः वर्तते, तावदेव सर्वावत् इत्यत्र। अतः गौणत्वम् अस्ति चेत् तस्य सर्वनामत्वं न भवति, सर्वनामत्वम् अस्ति चेत् तर्हि तस्य पुंवद्भावः अपि न भवति। अतः स्वरूपनिर्देशमात्रार्थं तत्र सर्वाशब्दः प्रयुक्तः वर्तते इति भावः। यतो हि संज्ञोपसर्जनीभूताः न सर्वादयः इति अस्माभिः पूर्वं विस्तरेण पठितं वर्तते। सर्वनामसंज्ञा एव अस्य न भवति गौणत्वात्, तर्हि सर्वनाम्नो वृत्तिमात्रे पुंवद्भावः इत्यनेन पुंवद्भावोऽपि न भवति, ततः टापः निवृत्तिरपि न भवति, ततः सर्ववत् इत्यपि तत्र नोच्यते इति। अपि च यदि अत्र सर्ववत् उच्यते तर्हि अपि तत्र प्रातिपदिकग्रहणे लिङ्गविशिष्टस्य विग्रहणमिति परिभाषां पुरस्कृत्य तत्र समन्वयनं कर्तव्यं स्यात् मूले। परन्तु असन्देहार्थं सर्वावत् इत्येव उक्तं, गौणत्वं च सर्वा इति शब्दस्य तत्र मन्यते इति। सम्यक्। इति किम् इति एकः शब्दः अत्र मकारान्तेषु मकारान्तस्त्रीलिङ्गेषु अत्र स्वीकृतः। सम्यक्। अग्रे कथयति नाम अन्यः कश्चन मकारान्तः शब्दः अधुना विचार्यमाणः वर्तते। स च शब्दः वर्तते इदम् इति। एवं खलु? तत्र कथयति अथ इदं शब्दस्य स्त्रीत्वे विशेषमाह, नाम स्त्रीत्वविवक्षायाम् अत्र विशेषः उच्यमानः वर्तते इति सूत्रं वर्तते। किं? यः सौ, अथवा वक्तुं शक्नुमः यस्सौ इति। समीचीनं। तर्हि तत्र यः इति यत् पदं वर्तते तत्पदं प्रथमान्तं वर्तते, प्रथमाविभक्तेः एकवचनान्तं भवति। इदं यद् शब्दस्य प्रथमान्तं नास्ति। अयं तु य इति अकारान्तस्य प्रथमान्तः भवति, अथवा प्रथमान्तं पदं य इति अकारान्तस्य भवति इति, यः इति। एवं खलु? तत्र अकारः उच्चारणार्थः वर्तते, व्यञ्जनं मात्रं य इति तत्र विवक्षितं वर्तते। सौ इति तु सप्तमी विभक्तिः भवति, सप्तमी विभक्तेः एकवचनं भवति। सु इति शब्दस्य, सु इति प्रत्ययः विवक्षितः। कथयति इदमो मः इत्यतः इदम् इत्यनुवर्तते, साप्तमिकमिदं सूत्रं वर्तते। एवं खलु? अतः तस्मात् सूत्रात् इदमः इति अनुवर्तते, तत् षष्ठ्यन्तं भवति, तद्धितेषु पठिष्यते तत् सूत्रम्। अग्रे कथयति
दश्च इत्यतः दः इति च षष्ठ्यन्तम् अनुवर्तते। दश्च इत्यस्मात् सूत्रात् दः इति षष्ठ्यन्तम् अनुवर्तते। सम्यक् अग्रे कथयति तदाह इदमो दस्य इति नाम सूत्रार्थं कथयति। मूले पश्यामः। इदमः दस्य यः स्यात् सौ नाम इदम् इति शब्दस्य यः दकारः वर्तते तस्य दकारस्य स्थाने यकारादेशः भवति कदा यदा इदं शब्दात् परतः सु इति प्रत्ययः भवति तदा। सम्यक् अग्रे कथयति पुंसि तु नेदं प्रवर्तते नाम पुंसि एतस्य प्रवृत्तिः न भवति। कुतः इदोय पुंसि इति विशिष्य विधेः नाम विशेषेण तत्र अस्य अपवादः पुंलिङ्गे इदोय पुंसि इति आरब्धः भवति यश्च अस्माभिः अयम् इमौ इमे इत्यादि रूपसाधनवेलायां पूर्वं पठितः एव। सम्यक् कथयति नापि क्लीबे नाम क्लीबलिङ्गे अपि नपुंसकलिङ्गे अपि अस्य प्रवृत्तिः न भवति अग्रेपि न भविष्यति। यतो हि इदं शब्दः इति मकारान्ततया नपुंसकलिङ्गप्रकरणे अग्रे पठिष्यते हलन्तनपुंसकलिङ्गप्रकरणे अतः तत्रापि अस्य प्रवृत्तिः न भवति। कुतः तस्य सोः लुका लुप्तत्वात् नाम तत्र नपुंसकलिङ्गे विद्यमानात् इदम् इति शब्दात् सुप्रत्ययः यः भवति तस्य लुका लुप्तत्वं भवति। प्रत्ययलक्षणत्वेन नलुमताङ्गस्य इति प्रत्ययलक्षणाभावत्वेन तत्र सुप्रत्ययः एव न लभ्यते इति कृत्वा तत्र यत्तुन्न प्रवर्तते एतेन यः सौ इत्यनेन। सम्यक् कथयति ततश्च परिशेषात् स्त्रियामेवेदं नाम अवशिष्टं किं तर्हि स्त्रीलिङ्गस्थः एव इदमिति शब्दः अवशिष्टः अतः स्त्रीलिङ्गे एव इदं भवति इति भावः। सम्यक् इति अस्य सूत्रस्य अर्थः बोधितः। तत्र मूले इदमो मः इति खलु कथयन्नस्ति। किमर्थमिदं कथयन्नस्ति इति चेत् तत्र इदमो मः इत्यनेन मकारस्य मकारः भवति। व्याख्यातः कथयिष्यति यथाक्रममेव गच्छन्तः भवामः अग्रे कथयिष्यति। कथयति इयम् इति नाम रूपसिद्धिं साधयितुम् आरब्धवान्। कथयति इदं स इति स्थिते दकारस्य यत्वे एवं खलु किं जातम् इयं यतोहि दकारस्य स्थाने य इति भवति। कथयति इदं स इति स्थिते नैव यदा यत्त्वं कृतं तदा तु यकारेण खलु भाव्यम् अतः कथम् इदं य इति उच्यते पुनः इति चिन्तयामि। अतः इयं स इति वक्तव्यम्। इयं स इति स्थिते कथयति त्यदाद्यत्वं बाधित्वा नाम त्यदादिनामः इत्यनेन सूत्रेण इदम् इत्यस्य मकारस्य स्थाने अकारः प्राप्तः भवति अत्वं प्राप्तं भवति। परन्तु कथयति इदमो मः इति मकारस्य मकारे कृते मूले सूत्रमस्ति खलु इदमो मः एतेन मकारस्य मकारे कृते हल्ङ्यादिना सुलोप इति भावः नाम मकारस्य मकारः एव भवति। नाम मकारस्य मकारविधानस्य प्रयोजनं भवति यत् तत्र च्यदादिनामः इति न प्रवर्तते इति च सूत्रं पूर्वं पठितं। सम्यक् अतः मकारस्य मकारविधानसामर्थ्यात् तत्र विद्यमानः यः मकारः वर्तते तस्य स्थाने त्यदाद्यत्वं न भवति। अतः तत्र इयम् इत्येव रूपं सिद्धं भवति। सुप्रत्ययः भवति तस्य हल्ङ्याभ्यो दीर्घात् सुदिस्य वृत्तं हल् इत्यनेन लोपः भवति इति भावः। सम्यक् अग्रे कथयति इदम् औ इति स्थिते प्रक्रियां दर्शयति नाम प्रथमाविभक्तेः एकवचने रूपं साधितम् इदानीं द्विवचने किं रूपं स्यात् तद् दर्शयति। कथयति त्यदाद्यत्वमिति नाम इदम् औ इत्यवस्थायां त्यदादिनामः इत्यनेन इदम् इत्यस्य मकारस्य स्थाने अकारः विधीयते। सम्यक् अतः इद अ औ एवं खलु तदेव कथयति त्यदाद्यत्वे सति पररूपे नाम अतो गुण इत्यनेन पररूपं विधीयते। इद औ कथयति अदन्तत्वात् टापि एवं खलु इद आ औ यतोहि स्त्रीत्वविवक्षायां मूलशब्दात् टाप् भविष्यति। इद आ औ कथयति दश्चति दकारस्य मत्वे
एवं किल दश्च इत्यनेन सूत्रेण तत्र दकारस्य मत्वं क्रियते। का स्थितिः जाता? इम आ औ, इम आ इत्यत्र सवर्णदीर्घः इमा औ कथयति, तदेव इमा औ इति स्थिते, नाम दश्च इति सूत्रं यत् पूर्वं पठितं तदत्र स्मर्तव्यं। सम्यक् कथयति, इमा औ इति स्थिते औङ् आपः इति शीभावे, नाम औ इत्यस्य स्थाने शी इति आदेशः भवति, तस्य इ इति अवशिष्यते। शीभावे आदगुणे इमे इति रूपम्, अतः द्विवचने किं रूपं सिद्धम्? इमे। अतः इयम् इमे, बहुवचने इमाः इति रूपं। तत्रापि प्रक्रियां कथयति व्याख्याता। इमाः इति कथयति जसि त्यदाद्यत्वं, नाम इदं जस्, मकारस्य अकारः इद अ जस् पररूपं, द्वयोः अकारयोः पररूपं भवति इद जस्। टाप् इद आ जस्, दश्च इत्यनेन दकारस्य मकारः इमा अस्, पूर्वसवर्णदीर्घ इति भावः। प्रथमयोः पूर्वसवर्ण इत्यनेन पूर्वसवर्णदीर्घो भवति इमास् इति सिद्ध्यति। सस्य ऋत्वे विसर्गे सति इमाः इति रूपं सिद्धं भवति। अतः इयम् इमे इमाः एवं रीत्या स्त्रीलिङ्गे रूपं भवति, रूपाणि प्रथमायां भवन्ति। अग्रे कथयति व्याख्याता, अत्र विभक्तौ सत्यां त्यदाद्यत्वं पररूपं टाप् च सर्वत्र भवन्ति इति बोध्यम् इति। खलु, नाम विभक्तिः यदा परतः भवति तदा त्यदाद्यत्वं पररूपं टाप् इति च सर्वत्र भवन्ति। सर्वत्र नाम इतः अग्रे आगमिष्यमाणेषु रूपेषु अपि इति वा, अस्तु द्रक्ष्यामः। कथयति, इमा इत्यत्र इमा अस् इति स्थिते पूर्वसवर्णदीर्घः इति। अयं तु उक्तः एव न, अत्र इमा इत्यनन्तरम् अस् इति भवति खलु। पूर्वसवर्णदीर्घे सति सस्य ऋत्वे विसर्गे सति इमाः इति रूपं भवति किल। अस्य वचनस्य द्विरुक्तिः जाता वा इति भाति, यतोहि पूर्वमपि जसि त्यदाद्यत्वं पररूपं टाप् दश्च इति मः पूर्वसवर्णदीर्घ इति भावः इति पूर्वमुक्तं खलु। पुनः अत्र इमा इत्यत्र इमा अस् इति स्थिते पूर्वसवर्णदीर्घ इति कथयन् अस्ति। अग्रे कथयति, जसः शी इति तु न, नाम जसः स्थाने शी इति तु न भवति। कुतः? टापि कृते अदन्तात् परत्वाभावात्, नाम टाप् यदा कृतः भवति तदा अकारात् परतः जस् न लभ्यते। अतः सति सर्वनामत्वे अपि प्रकृते जसः स्थाने शी इति आदेशस्तु न भवति इति भावः। सम्यक्। एवं तर्हि एषा तत्र प्रथमा विभक्तिः अस्माभिः पाठिता। द्वितीयायां कथयति व्याख्याता इङ्गितं करोति, इमामिति मूले पश्यन्तु। मूले दश्च इत्युक्त्वा त्यदाद्यत्वं टाप् दश्च इति मः इति उक्त्वा इमे इमाः इति, इयम् इमे इमाः इति रूपत्रयं प्रदाय ततः परतः, नाम ततः अनन्तरमत्र द्वितीयां विभक्तिम् आरब्धवान् अस्ति। मूले अपि व्याख्याता अपि, मूलग्रन्थकारोऽपि व्याख्याता अपि। तत्र इमामिति इति कथयति अत्वपररूपटाबमत्वेषु कृतेषु, नाम अत्वं केन त्यदाद्यत्वं, का स्थितिः? इद अ अं पररूपम्, इद अं टाप्, इदा अं मत्वं दश्च, इमा अम्। इदानीम् इमा अम् इत्यवस्थायां पूर्वरूपं भवति खलु इमां। सम्यक्, तदेव कथयन् अस्ति अग्रे, कृतेषु अमिपूर्वः इति भावः। अमिपूर्वः इत्यनेन पूर्वरूपं भवति। एवं खलु। इमे इति औटि औवत्, एवं किल, नाम औटि औवत्, नाम सु औजस्, औ इति प्रत्यये परतः औटि परतः यथा अस्माभिः प्रथमद्विवचने रूपं साधितं खलु, तद्वद् अत्रापि इति भावः इमे। अग्रे कथयति, इमा इति कथयति अत्वपररूपटाबमत्वेषु पूर्वसवर्णदीर्घः, नाम
तत्र अत्वं भवति, त्यदादिनामः पररूपं भवति। इद नाम अत्वे सति इद अ शस्, शसः अस् इति अवशिष्यते खलु, पररूपं भवति इद अस्। टाप् इद आ अस्, सवर्णदीर्घः इदा अस् मत्वेषु, नाम दश्च इत्यनेन दकारस्य मकारः, इमा अस्। तदनन्तरं कथयति पूर्वसवर्णदीर्घः, प्रथमे पूर्वसवर्णदीर्घः इत्यनेन पूर्वसवर्णदीर्घो भवति। अतः इदास् सस्य ऋत्वे विसर्गे सति, क्षन्तव्यः, इमास् सस्य ऋत्वे विसर्गे सति इमाः इति रूपं सिद्धं भवति। अग्रे कथयति स्त्रीत्वान्नत्वा भावः इति भावः, न प्रकृते तस्मात् छसो नः पुंसि इत्यनेन सूत्रेण सकारस्य स्थाने नकारस्तु न शङ्कनीयः। कुतः? यतोहि तत्कार्यं तु स्त्रीलिङ्गे एव उक्तं, क्षन्तव्यः, पुल्लिङ्गे एव उक्तं वर्तते, इदं कार्यं तु तावत् स्त्रीलिङ्गे वर्तते इत्यर्थः। सम्यक्। अग्रे कथयति अनयेति, नाम द्वितीयाविभक्तेः रूपाणि अपि साधितानि। इदानीं तृतीयाविभक्तिविषये कथयति। अनयेति कथयति, नाम क्रमशः अग्रे प्रक्रियां कथयन् अस्ति। मूले अपि अनया इति प्रदत्तमेव खलु, अतः तत्र कथयन् अस्ति इदम् आ इति स्थिते अत्वम् अर्थात् त्यदादिनामः, इद आ एवं खलु। अग्रे पररूपम् अधोगुणे इद आ, टाप् अजाद्यतष्टाप्, इद टाप् आ अर्थात् टा इति प्रत्ययस्य आ, अतः इदा आ नाम सवर्णदीर्घे सति इदा आ इति भवति। सम्यक्। अग्रे कथयति अनाप्यकः, पूर्वं पठितं खलु सूत्रं, कथयति इति इद् इत्यस्य अन् आदेशः, एवं खलु। तर्हि अन् आ तदेव कथयन् अस्ति अग्रे, अन् आ इति स्थिते आङिचापः इति एत्वे, एवं खलु। आङिचापः इत्यनेन सूत्रेण तत्र आ इति अस्ति खलु, टाब्रूपः आ, तस्य स्थाने एत्वं। तर्हि का स्थितिः जाता? अन् ए आ, अने आ इति जातं। कथयति आयादेशः अनय आ, अनया इति भावः, नाम एवं रीत्या रूपम् अत्र सिद्धं भवति इति भावः। सम्यक्। कथयति टा प्रभृति अजादौ सर्वत्र अन् आदेशः इति बोध्यं। अजादौ परतः अनाप्यकः इत्यनेन सर्वत्रापि अन् इति आदेशः अवगन्तव्यः इति भावः। तर्हि अनया इति रूपं दत्तं। द्विवचने कथयति, व्याख्याता तत्र इङ्गितं करोति, हलिलोपः इति कथयति भ्यामादौ हलि इत् इत्यस्य लोपः इत्यर्थः। न भ्यामादौ हलि, भ्यामादिः हल् यदा परतः भवति तदा इद् इत्यस्य लोपः भवति इति भावः। इकारस्य लोपः भवति इति भावः इदम् इति शब्दस्य, एवं खलु। कथयति आभ्याम् इति, मूले आभ्याम् इति रूपं दत्तं खलु। कथयति इदं भ्याम् इति स्थिते इदो लोपे, नाम इकारस्य इति न, इद् इति भागस्य एव लोपः। नाम इदम् इत्यत्र इद् इति यावान् भागः वर्तते, दकारान्तः भागः, तस्य लोपः। अर्थात् इकारद् इति वर्णस्य च, नाम इकारदकारयोः लोपः भवति इति भावः। कथयति तर्हि किमवशिष्टम्? अम्भ्याम् अत्वे, नाम त्यदादिनामः अभ्यां पररूपे, अभ्यां टापि, आभ्यां सवर्णदीर्घः, आभ्यां च नाम टापि च रूपमिति भावः। नाम आभ्याम् इति रूपं सिद्धं भवति इति भावः। अतः पूर्वं पठितं हलिलोपः इति स्मार्यते। सम्यक्। कथयति आभिरित्यपि एवमेव, नाम भिसि परतः तत्रापि एवमेव प्रक्रिया, आभिः इति रूपं साधनीयं। मूले तत्र आभ्याम् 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 आभिः, अर्थात् आदौ क्रमशः भ्यामि परतः यानि रूपाणि भवन्ति त्रीण्यपि तानि उक्त्वा तृतीयविभक्तेः बहुवचनान्तं ततः उक्तवान् आभिः। वस्तुतः आभ्याम् आभिः, आभ्याम् आभ्यः,
ततः पुनः आभ्याम् एवं रीत्या यदि कथयति तर्हि एकः क्रमः भवति। अस्तु, ग्रन्थकर्तुः तत्र स्वातन्त्र्यं भवतु नाम, अथवा सौकर्येण भ्यां परतः यानि रूपाणि भवन्ति तानि समानानि एव भवन्ति इति कृत्वा युगपदेव कथयामि इति वा तत्र चिन्तितं स्यात् ग्रन्थकारेण। भवतु। ततः तत्र अग्रे कथयति, तर्हि तृतीया सिद्धा खलु, चतुर्थ्याम् अस्यै इति रूपं भवति। मूले अस्यै इत्युक्तं खलु, कथयति तत्रापि प्रक्रियां दर्शयति व्याख्याता। इदम् ए इति स्थिते, एवं खलु, अत्वपररूपटाप्सु, नाम इदमित्यत्र मकारस्य स्थाने अकारः भवति। इद ए अर्थात् ङे इत्यस्य ए इति अवशिष्यते किल, सः ए इति अस्ति उच्यमानः। सम्यक्। पररूपम् अर्थात् अत्वानन्तरं पररूपं भवति खलु, दकारोत्तरवर्ती अकारः मकारस्य स्थाने च आगतः अकारः अनयोः स्थाने, तर्हि अ इत्येव आगच्छति। इद ए, टाप् टाप् भवति अजाद्यतष्टात्, इदा ए। कथयति स्याडागमः केन, सर्वनाम्नः स्याढ्रस्वश्च, एवं खलु। का स्थितिः जायते, इदा स्या ए, एवं खलु। अग्रे कथयति ह्रस्वत्वे, स्याडागमे ह्रस्वत्वे इदो लोपः इति भावः इति, एवं खलु। नाम तत्र इदा स्याट् ए, नाम इदा स्या ए इति अस्ति खलु। ततः प्रकृते ह्रस्वत्वम् इत्युच्यते। तस्य नाम ह्रस्वत्वम् अत्र कस्य विवक्षितम्? आम्, तेनैव सर्वनाम्नः स्याढ्रस्वश्च इति उक्तं खलु। तर्हि सर्वनाम्नः परतः विद्यमानस्य ङिताम् स्याडागमः स्यात् इत्युच्यते खलु। अपि सर्वनाम्नः यः टाबन्तः वर्तते तस्य ह्रस्वः भवति इति भावः, स्याडागमे ह्रस्वत्वे। तर्हि का स्थितिः जाता, इद स्या ए, सम्यक्। इदो लोपः इति कथयति केन, हलिलोपः इत्यनेन, एवं खलु। किमवशिष्टम्, अ स्या ए वृद्धिः, स्या ए इत्यनयोः वृद्धिः, स्यै अस्यै अस्यै इति रूपं सिद्धं भवति। सम्यक्। कथयति अस्याः इत्यप्येवमेव, नाम तत्र तदेव अस्यै इति चतुर्थीविभक्तेः एकवचने किल, द्विवचनस्य रूपं तु मूले प्रदत्तमेव पूर्वम् आभ्यां, बहुवचने आभ्यः इति, तत्पूर्वदेव साधनीयम्। आभ्यः इति पूर्वं न दत्तं, परन्तु भिसि परतः या प्रक्रिया भवति सा एव भ्यसि परतः अपि भविष्यति। पञ्चम्याः एकवचने अस्याः इति प्रदत्तं वर्तते मूले, तत्र व्याख्याता कथयति अस्याः इत्यप्येवमेव। तर्हि कथम्, इदं ङसि, इदम् अस्, ङसि इत्यस्य अस् इति अवशिष्यते। अत्वपररूपटाप्सु इदा अस् इति भवति, एवं खलु। अत्वपररूपटापः कृत्वा, सम्यक्। कथयति स्याडागमे इदा स्या ए, एवं खलु। तदनन्तरं नैव, आम्, इदा स्या अस्, ङसि इत्यस्य अस् इति अवशिष्यते, स्यास् इति भविष्यति, एवं खलु। ह्रस्वत्वं तेनैव, इद स्या अस्, इदो लोपः अ स्या अस्, अस्यास्, सस्य ऋत्वविसर्गे सति अस्याः इति रूपं सिद्धं भवति इति भावः। सम्यक्। तदनन्तरं तत्र पञ्चम्याः द्विवचने आभ्यां, बहुवचने आभ्यः, षष्ठी एकवचने रूपम् अस्याः इत्येव, द्विवचने रूपं दत्तमस्ति मूले अनयोः। व्याख्याता कथयति इदम् औस्, औस् इति न ओस् इति, तत्र लेखने दोषः जातः अस्ति। औस् तु यः कोऽपि प्रत्ययः नास्ति,
तत्र ओकारः कर्तव्यः। अस्तु, इदम् ओस् इति स्थिते इदमः इदः अनादेशे, एवं खलु, अनाप्यकः, एवं खलु, यतोहि अजादिविभक्तिः परतः वर्तते इति कृत्वा। सम्यक्। ततः इदमः इदः अनादेशे, का स्थितिः जाता? अना ओस् कथयति? नैव, अनम् ओस्, इदमः अनादेशः कृतः खलु, अन म ओस्, तदनन्तरम् अत्वम्, अन अ ओस् पररूपम्, अन ओस्, परन्तु पररूपस्य अपेक्षा अस्ति वा? पश्यन्तु, इदम ओस् इति स्थिते इदमः इदः अनादेशः, नाम इदम् इत्यस्य सत्यं सत्यं सत्यम् इदिति दकारं यावतः एव अन् इति आदेशः खलु, तदुत्तरवर्ती अकारस्तु तथैव तिष्ठति। अतः अन् अ म ओस्, अन म ओस्, तदनन्तरं म इत्यस्य चिरादिनामः इत्यनेन अत्वम्, अन अ ओस्, तदनन्तरं पररूपम् अन ओस्। सम्यक् कथयति? टाप्सु, नाम टाप् अपि भवति, अना ओस्, आङ्जापः इति एत्वे, अने ओस् अयादेशः, अनय ओस् अनयोः इति भावः। सम्यक्। एषा च प्रक्रिया अस्माभिः पूर्वं पठिता वर्तते। टाप् अत्र विशेषः वर्तते, तावदेव। अग्रे कथयति? आं, तर्हि द्विवचनस्य रूपं साधितं खलु, बहुवचने रूपम् अस्ति आसां, तत्र कथयति, नाम मूले आसाम् इति रूपं प्रदत्तं खलु, तत्र प्रक्रियां स्मारयति व्याख्याता। इदम आम् इति स्थिते अत्वपररूपटाप्सु, नाम अत्वम्, इद अ आम्, पररूपम् इद आम्, टाप् इद आ आम्, सवर्णदीर्घः इदा आम्, सुटि इदो लोपः, एवं खलु, सुटि परतः इदः लोपः भवेत्, हलिलोपः इति वा? तर्हि इद् क्षन्तव्यः, इद आम् इत्यत्र आस्म खलु, तर्हि तत्र लोपः जातः। इद् इत्यस्य किमवशिष्टम्? आ आम्, यतोहि टाप् अपि कृतः वर्तते खलु, अतः आ आम्। सुटि, सुटि इत्यनेन आमि सर्वनाम्नः सुट् इति सुट्, एवं खलु? आमां। तर्हि आ साम्, नैव, इदा साम्, इदा साम् इत्यवस्थायां हलिलोपः इत्यनेन इद् इत्यस्य लोपः, अतः आसां मेलनेन आसाम् इति रूपं तत्र सिद्धं भवति। सम्यक्। अग्रे कथयति? अस्याम् इति कथयति? इदम् इ इति स्थिते अत्वपररूपटाप्सु, एवं खलु, इद अ इ पररूपम् इद इ टाप् इदा इ, अर्थात् टापि सति सवर्णदीर्घः। कथयति? टाप्सु ङेरामि, नाम ङेः स्थाने आम् इति भवति, ङेराम्द्याम्निभ्यः, एवं खलु, स्याडागम, तस्य स्याडागमश्च, एवं खलु। तर्हि इदा स्याम्, इदा स्या आम् इति भावः, इदा स्यां ह्रस्वत्वे इद स्याम् इदो लोपः, अस्याम् इति भावः, मेलनेन अस्याम् इति रूपं सिद्धं भवति। अत्र प्रक्रिया सरला अतः जायमाना अस्ति यतोहि पूर्वम् अस्माभिः अत्र एतत् सम्बन्धीनि सूत्राणि पठितानि वर्तन्ते सर्वाशब्दवत्, नाम सर्वाशब्दनिरूपणावसरे। सम्यक्। अग्रे कथयति? आस्विति, द्विवचने अनयोः इति पूर्ववदेव, नाम षष्ठीद्विवचनवदेव बहुवचने आसु इति भवति, एवं किल? तत्र कथयति? इदं सु इति स्थिते अत्वपररूपटाप्सु, अर्थात् इद अ सु, इद सु टाप् इदा सु सवर्णदीर्घः इदा सु। सम्यक्। कथयति? इदो लोपः, हलिलोपः इत्यनेन लोपः, तर्हि किमवशिष्टम्? आसु, तावदेव, आसु इति रूपं सिद्धं भवति। सम्यक्।
अग्रे व्याख्यातः कथयति अन्वादेशे तिथि मूले पश्यन्तु अन्वादेशे तु एनाम् एने एनाः एनया एनयोः एनयोः एवं खलु अन्वादेशविधानं पूर्वं पठितम् अस्माभिः अन्वादेशश्च कः भवति इत्यपि पठितं तत्र कथयति द्वितीया टौ स्वेनः इति एनादेशे टापि रमावद्रूपाणि इति भावः नाम द्वितीयायां टा विभक्ति परतः अपि च ओस् विभक्ति परतः च एन इति आदेशः भवति अतः द्वितीयायां तु तदेव एनाम् एने एनाः इत्यादीनि रूपाणि भवन्ति तृतीया विभक्तेः एकवचने एनया सप्तमी विभक्तेः द्विवचने एनयोः षष्ठी द्विवचने च एनयोः इति रूपद्वयं षष्ठी विभक्तेः द्विवचने सप्तमी विभक्तेः द्विवचने च इमानि रूपाणि भवन्ति तत्र किमपि न इदम् इत्यस्य शब्दस्य स्थाने एन इति आदेशः भवति सः अकारान्तः तस्मात् टाप् भवति अतः रमाशब्दस्य यथा रूपाणि भवन्ति तथा एन तत्र एनादेशः पक्षे नाम अन्वादेशे एनादेशः पक्षे द्वितीया टौ स्वेनः इत्यनेन सा व्यवस्था ज्ञेया इति भावः व्याख्यातः कथयति इति मान्ताः नाम मकारान्ताः शब्दाः एवं रीत्या अत्र सम्पन्नाः भवन्ति मूले अपि उक्तम् इति मान्ताः नाम मकारान्ताः शब्दाः अत्र उपसंहृताः इति भावः सम्यक् इदानीम् अग्रे कथयति व्याख्याता अथ जकारान्ताः निरूप्यन्ते इति न मकारान्तः सम्पन्नः जकारान्तानां विषये उच्यते जपगडदश् अस्तु स्रज्जशब्दं व्युत्पादयति कः शब्दः स्रज्जशब्दः कथयति ऋत्युगिति मूले पश्यन्तु ऋत्युगि आदिना नाम इत्यादिना सूत्रेण सृजेः क्विन् ऋत्युगादिना सृजेः क्विन् सृज धातुः वर्तते तस्मात् क्विन् भवति व्याख्याता कथयति सृज विसर्गे अस्मात् क्विन् ऋकारात् परः अमागमः मूले उक्तं खलु अमागमश्च न ऋवर्णात् परतः अ इति अम् इति आगमः भवति सः मित् तदेव कथयन् अस्ति मकारः इत् एवं खलु अग्रे कथयति ऋकारस्य यणरेफः नाम अमागमे सति नाम मिदजोन्त्यात् परः इति परिभाषाबलात् सृज इत्यत्र ऋवर्णः यः वर्तते तस्मात् परतः आगत्य अयम् अं तिष्ठति अतः सृ अ ज इति स्थितिः जायते इको यणचि इत्यनेन ऋवर्णस्य स्थाने रेफः भवति स र ज स्रज इति जायते कथयति स्रजशब्दः स्त्रीलिङ्गः मूले उक्तं निपातितः नाम एवं रीत्या अत्र क्विन् प्रत्ययः अमागमश्च निपातितः वर्तते इति भावः अग्रे कथयति माल्यं माला किं किमुक्तं स्रजशब्दः स्त्रीलिङ्गः तत्र कोशोदाहरणं प्रस्तौति किं माल्यं माला स्रजो मूर्ध्नि इत्यमरः नाम अमरकोशे एवं रीत्या उक्तम् अस्ति एते पर्यायशब्दाः अपि अस्य ज्ञातुं शक्याः अस्माभिः अग्रे उच्यते स्रक् स्रग् इति कथयति मूले रूपद्वयं प्रदत्तं खलु स्रक् स्रग् अग्रे कथयति क्विन् प्रत्ययस्य कुः इति कुत्वं जष्टु चत्वेषि इति भावः नाम क्विन् प्रत्ययस्य कुः इत्यनेन स्रज् इति जकारस्य स्थाने च छ ज क ख ग गकारः आगच्छति सत्यं गकारः आगच्छति स्रग् इति भवति अतः जष्ट्वं क्विन् प्रत्ययस्य कुः इत्यनेन कुत्वं भवति खलु तत्र जकारः अस्ति च छ ज शब्दे मूलतः जकारः अस्ति सृज इति तस्य कुत्वानन्तरं गकारः एव लभ्यते खलु वा न वा गकारः एव यदि लभ्येत तर्हि तत्र आम् पुनः जष्ट्वं वक्तव्यं वा अथवा पर्जन्यवलक्षणप्रवृत्तिः स्यात् वा इति भाति
झलां झषोन्ति इत्यनेन पर्जन्यवल्लक्षणप्रवृत्त्या गकारस्य ककारः एव, परन्तु झल् झवै घाढः धश् जवगडदश् सत्यं सत्यं भवितुमर्हति। अत एव व्याख्याता तथा उक्तवान्। किं जस्तु चर्त्वे इति भावः। तर्हि पर्जन्यवल्लक्षणप्रवृत्त्या गकारस्य गकारः एव, ततः च वावसाने इत्यनेन विकल्पेन चर्त्वे सति रूपद्वयं स्रक् स्रग् इति। स्रजौ स्रजः एवं खलु। तर्हि सम्बोधने कथं हे स्रक् हे स्रग् हे स्रजौ हे स्रजः एवं किल। तदनन्तरं द्वितीया स्रजं स्रजौ स्रजः, तृतीया स्रजा। तृतीया द्विवचनस्य रूपं दत्तम् अस्ति मूले स्रग्भ्याम् इति एवं खलु। ततः बहुवचने स्रग्भिः, अत्र तदेव जष्टुचर्त्वं सर्वत्र स्मर्तव्यं। भ्यामादौ परतः, यतोहि स्वादिषु सर्वनामस्थाने इत्यनेन पदत्वं भवति, अतः जष्टुम् अपि भवति। चतुर्थी स्रजे स्रग्भ्यां स्रग्भ्यः, पञ्चमी स्रजः स्रग्भ्यां स्रग्भ्यः, षष्ठी स्रजः स्रग्भ्यां स्रग्भ्यः, षष्ठी स्रजः स्रजोः स्रजां, सप्तमी स्रजि स्रजोः मूले दत्तम् अस्ति सप्तम्याः रूपं स्रक्षु। तर्हि स्रज् सु जष्टुं स्रग् सु। तदनन्तरं खरिपरे झलाञ्चरः स्युः एवं खलु वानवः। तर्हि गकारस्य स्थाने ककारः इति किल। अतः स्रक्सु षत्वं स्रक्षु स्रक्षु इति रूपं सिद्धं भवति एवं खलु कथयति। इति जानताः नाम जकारान्ताः शब्दाः इत्येवं रीत्या अत्र सम्पन्नाः भवन्ति इति भावः। सम्यक्। जकारान्तेषु स्त्रियाम् एकमेव शब्दं प्रसिद्धम् अत्र स्वीकृतवान् ग्रन्थकारः। अग्रे कथयति व्याख्याता अथ दकारान्ताः निरूप्यन्ते इति कथयति। कथयति त्यद् शब्दस्य प्रक्रियां दर्शयति। नाम दकारान्तेषु त्यद् शब्दः एवं किल सर्वनामगणे त्यद् शब्दस्य प्रक्रियां दर्शयति। त्यदाद्यत्वम् इति मूले उक्तं खलु, त्यदाद्यत्वम् एवं किल। तर्हि तत्र त्यदादिनामः इत्यनेन सूत्रेण त्य अ सुप्रत्ययः, विभक्तिः अपि परतः अपेक्षिता खलु। कथयति विभक्तौ अत्वे पररूपे टापि नाम अत्वं भवति, पररूपं च भवति। त्या सु पररूपं नाम टाप् भवति, त्या आ सु त्या इति रूपं कथयति। तदोस्सावनन्त्ययोः इत्यनेन तकारस्य स्थाने सकारः अपि अवगन्तव्यः। अतः स्या इति भवति। सुप्रत्ययस्य तु हल्ङ्यादिना लोपः भवति स्या इति। कथयति सर्वत्र ततः सर्वावद्रूपाणि स्यास्ये स्याः स्यां से स्याः स्यया स्याभ्यां स्याभिः एवं खलु। तदनन्तरं चतुर्थी स्यै एवं खलु। स्यै स्याभ्यां स्याभ्यः। पञ्चमी स्याः स्याभ्यां स्याभ्यः। षष्ठी स्यायाः सर्वस्याः स्यस्याः इति भविष्यति खलु। अरे रे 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 तदोस्सावनन्त्ययोः इत्यनेन सर्वत्र न भवति खलु। मया दुष्टानि रूपाणि उक्तानि, पुनः वदामि। स्यात्येत्याः, यतोहि तदोस्सावनन्त्ययोः इत्यनेन तकारस्य सकारादेशस्तु सौ परतः एव एवं खलु। अतः स्यात्येत्याः त्यां ते त्याः त्यया त्याभ्यां त्याभिः। चतुर्थी त्यै त्याभ्यां त्याभ्यः। पञ्चमी त्याः। पञ्चमी तत्र सर्वस्याः इति उच्यते खलु। तर्हि त्यस्याः एवं खलु। त्यस्याः त्याभ्यां त्याभ्यः। सम्यगेव सम्यगेव। त्यस्याः त्याभ्यां त्याभ्यः। षष्ठी त्यस्याः त्ययोः त्यासां। सप्तमी त्यस्यां त्यस्योः
त्ययोः त्यासु एवं रीत्या रूपाणि अस्तु अतः मूले अपि स्यात् एत्याः इति दत्तम् अग्रे गच्छति सौ तु तदोस्य सावनन्तो इति तकारस्य स इति विशेषः तच्च उक्तमेव अग्रे गच्छति एवमिति मूले पश्यन्तु एवं तत्र उक्तं खलु तद् यद् एतद् नाम तद् यद् एतद् एतेभ्यः विभक्तौ अत्वपररूपटाप्सु सर्वावद्रूपाणि तच्छब्दस्य तकारस्य सत्वम् एतच्छब्दस्य तु तकारस्य सत्त्वे आदेशप्रत्ययोः इति षत्वमिति विशेषः आं तर्हि तच्छब्दस्य रूपाणि कथं स्त्रीलिङ्गे सातेताः एवं खलु अन्या प्रक्रिया तदेव त्यदाद्यत्वं पररूपत्वं टाप् इत्यादिकं पूर्वदेव सातेताः तां तेताः तया ताभ्यां ताभिः तस्यै ताभ्यां ताभ्यः तस्याः ताभ्यां ताभ्यः षष्ठी तस्याः तयोः तासां तस्यां तयोः तासु इति सप्तमी यद् या ये याः यां ये याः यया याभ्यां याभिः यस्यै याभ्यां याभ्यः एवं खलु यस्याः याभ्यां याभ्यः षष्ठी यस्याः ययोः यासां सप्तमी यस्यां ययोः यासु सम्यक् एतदिति शब्दः अस्ति खलु तस्य तदेव उक्तवान् खलु व्याख्याता एतत् शब्दस्य तु तकारस्य सत्त्वे आदेशप्रत्ययोः इति षत्वमिति विशेषः एषा एते एताः सम्यक् द्विवचने एताम् एते एताः तृतीया एतया एताभ्याम् एताभिः चतुर्थी एतस्यै एताभ्याम् एताभ्यः पञ्चमी एतस्याः एताभ्याम् एताभ्यः षष्ठी एतस्याः एतयोः एतासां सप्तमी एतस्याम् एतयोः एतासु इत्येवं रीत्या रूपाणि अत्र अवगन्तव्यानि सम्यक् कथयति व्याख्याता इति दान्ताः नाम दकारान्ताः अत्र सम्पन्नाः मूलेऽपि उक्तम् इति दान्ताः तर्हि स्त्रीलिङ्गशब्देषु दकारान्ताः दकारान्तेषु अपि विशेषः दृष्टः नूतनं सूत्रं किमपि नास्ति प्राक्तनप्रक्रिया एव अत्र स्मर्तव्या समीचीनम् अग्रे कथयति अथ चकारान्ता निरूप्यन्ते व्याख्याता कथयति मूले तत्र वाक् इति शब्दः प्रदत्तः कथयति वागिति कथयति वचेः नाम वच इति धातोः क्विवचि इत्यादिना क्विप् खलु तत्र क्विप् विधायकम् इदं सूत्रमेव तत्र अस्माभिः अग्रे पठिष्यते किल नैव प्रायः औणादिकं सूत्रं वा इति भाति क्विवचि पृच्छि इत्यादिकम् अस्तु अथवा वार्तिकं वा इति स्मरामि क्विवचि प्रच्छायतस्तु कटज्जु प्रूजुषीणां दीर्घसम्प्रसारणञ्च इति कृदन्तेषु पठिष्यते भवतु नाम तेन सूत्रेण नाम तेन वचनेन वार्तिकं वा सूत्रं वा सद्यः भ्रमः अस्ति प्रायः वार्तिकम् इत्येव चिन्तयामि सूत्रं यदि स्यात् तर्हि तु निश्चयेन स्मृतिपथे आगच्छति स्म अस्तु इत्यादिना क्विप् दीर्घश्च नाम वच् इत्यस्मात् क्विप् वच् इत्यस्य च दीर्घः भवति वकारोत्तरवर्ती अकारः यः तस्य स्थाने आ इति आगच्छति एवं खलु अतः किं जातं वाच् इति वचिसोपि इति कथयति अग्रे वचिसोपि यजादिना इत्यनेन सम्प्रसारणाभावश्च इति सम्प्रसारणाभावश्च वचिसोपि वचि क्विवचि इत्यादिना एव तत्र सम्प्रसारणाभावः अपि उच्यते दीर्घोः असम्प्रसारणञ्च इत्येवं वर्तते तद् वार्तिकं सम्यक् सम्यक् कथयति वाच् इति रूपं सुलोपः वाच् सु भवति खलु सु इत्यस्य हल्ङ्यादिना लोपः चोः कुः कुत्वं भवति वाक् जस्त्वचर्त्वे वाक् वाग् इति रूपद्वयं लभ्यते एवं खलु अतः वाक् वाग् वाचौ वाचः
संबोधने हेवाक् हेवाग् हेवाचो हेवाचः, द्वितीया वाचं वाचौ वाचः, तृतीया वाचा वाग्भ्यं वाग्भिः, चतुर्थी वाचे वाग्भ्यं वाग्भ्यः, पंचमी वाचः वाग्भ्यं वाग्भ्यः, षष्ठी वाचः वाचो वाचां, सप्तमी वाचि वाचोः वाक्षु इति चान्ताः नाम चकारान्ताः एते शब्दाः सम्पन्नाः। मूले अपि उक्तम् इति चान्ताः। सम्यक्। इतः अग्रे पकारान्ताः शब्दाः अग्रिमे पाठे पठिष्यन्ते। अद्यतनपाठः अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तत्र हलन्तस्त्रीलिङ्गप्रकरणस्य अस्माकं क्रमे अयं द्वितीयः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।